प्यारे भक्तों, आज का दिन बेहद ही शुभ दिन है क्योंकि आज विजया एकादशी है। विजया एकादशी का हिंदू धर्म शास्त्रों में महत्वपूर्ण स्थान है। इस एकादशी का अर्थ है सब पर विजय प्राप्त करना। यदि आज के दिन कोई भी भक्त विष्णु भगवान का व्रत या फिर उनके मंत्रों का जाप करता है तो ऐसे व्यक्ति के जीवन में चारों तरफ से केवल शुभ समाचारों की प्राप्ति होती है। ऐसा भक्त अपने हर कार्य में अव्वल आता है। आज हम आपको जो मंत्र सुनाने वाले हैं वह खास विजय एकादशी के दिन विष्णु भगवान को समर्पित है। इस मंत्र के द्वारा विष्णु भगवान प्रसन्न होकर आपके घर में धन का भंडार लगा देंगे, बच्चों का भविष्य सुधर जाएगा, व्यवसाय में वृद्धि होगी। यदि किसी प्रकार का कोई केस वगैरह कोर्ट में अटका है तो वह भी आपके पक्ष में होगा। विष्णु भगवान द्वारा आपके सभी दुखों का आज नाश करके आपको एक नए जीवन की प्राप्ति होगी। बस आपको इस मंत्र को 108 बार आज पूर्ण श्रद्धा के साथ विष्णु भगवान के समक्ष जाप करना है। जब आप इस मंत्र को पूर्ण श्रद्धा के साथ जप करेंगे तो तभी से आपके जीवन के अच्छे दिन शुरू हो जाएंगे। और यदि किसी कारण से आप इस मंत्र को जप करने में असमर्थ हैं तो आपको घबराने की आवश्यकता नहीं है। बस आपको इस मंत्र को पूर्ण श्रद्धा के साथ 108 बार अपने मोबाइल फ़ोन में लगाकर सुनना है। ऐसा करने से भी आपको वही लाभ की प्राप्ति होगी जो मंत्र को जप करने से मिलती है। तो चलिए इस मंत्र की शुरुआत करते हैं। येन मंत्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। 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 येन मंत्रेण सर्वे
कार्यः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः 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 एकादश्यां पूर्यन्तां धनवान् भवामि। येन
मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।
येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।
येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।
येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।
येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। ये
मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन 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 मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन
मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। ये
येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। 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 येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।
येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।
मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि। येन मन्त्रेण सर्वे कार्याः एकादश्यां पूर्यन्तां धनवान् भवामि।